ओम श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्ष। हरि ओम। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हरतासि। त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वम् अवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानम् संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः। श्रीमहागणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्री एकदन्तगणेश स्तोत्र। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः। प्रणम्य तं प्रपूज्यादौ पुनस्तं मेनुमादरात्। तुष्टुवुर्वर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षय ऊचुः। सदात्मरूपं सकलादिभूतममायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रोपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपारचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः।
त्वदीय वीर्येण समर्थभूता मायातया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः त्वदीय सत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्त आपुस्तमजं त्रिसंस्थास्तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद् वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विभुवं विभुव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुशिष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जवलमद्य संस्था यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्ष्यति वै समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो विधिस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणोचलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितकमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तमकः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनश्च वै तूष्णीं भावं प्रपद्येव नन्रतृहर्ष संयुताः सतानुवाच प्रीतात्मा एकदन्तः स्तवेन वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरः शर्षिगणाश्किल मृणध्वं वरदोऽहं वो दास्यामि मनसीप्सितम् भवत्कृतं नदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगं लभे ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं यचयत पठतां शृणत्वां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं च श्लोकाश्चैवेकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ओचुः कर्पुटः सर्वे भक्तियुक्ता गजानन श्री सिद्धिविनायक स्तोत्र
जयोस्तु ते गणपते देहि मे विपुलां मतिं स्तवनं ते सदा कर्तुं स्फूर्ति यच्छ ममानिशम् प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकं त्वन्नाम्ना विक्लयं यान्ति दोषाः कलिमगलान्तका त्वदपदाब्जङ्कितश्चाहं नमामि चरणौ तव देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलः क्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वदपादयोरनन्यार्थी याचे सर्वार्थरक्षणं त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलं लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननोर्भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशुहस्तस्त्वं विघ्ननाशकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेशं त्वां जना जगुः नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपं नमामि एकदन्तं च दीनबन्धो नमाम्यहम् नमनं शम्भुतनयं नमनं करुणालयं नमस्तेस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या बालचन्द्रगणेशयो नैवास्त्याशा च मच्चित्ते त्वद्भक्तेस्तवनस्य च भवेत्येव तु मच्चित्ते ह्याशा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं तेस्तु पादयोः शरण्यं मम नन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं च लभते धनं पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडयां पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकं क्षणमासेः सिद्धिमाप्नोति न भवेदनृतं वचः गणेश चरणौ नत्वा ब्रूते भक्तो दिवाकरः हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं करतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः
त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्री एकदन्तगणेश स्तोत्र। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः प्रणम्य तं प्रपूज्यादौ पुनस्तं मेनुमादरात् तुष्टुवुर्स्वर्शसंयुक्ता एकदन्तं गणेश्वरं देवर्षय ऊचुः सदात्मरूपं सकलादिभूतममायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रोपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपारचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्त आपुस्तमजं त्रिसंस्थास्तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद् वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विभुवं विभुव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः। सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः। एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः।
त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जवलमद्य संस्था यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्ष्यति वै समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो विधिस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणोऽचलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितकमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तमकः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनश्च वै तूष्णीं भावं प्रपद्येव नन्रतृहर्ष संयुताः सतानुवाच प्रीतात्मा एकदन्तः स्तवेन वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरः शर्षिगणाश्किल मृणद्धं वरदोऽहं वो दास्यामि मनसीप्सितं भवत्कृतं नदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगं भल्लभे ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं यचयत पठतां शृणत्वां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं च श्लोकाश्चैवेकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ओचुः कर्पुटः सर्वे भक्तियुक्ता गजानन श्रीसिद्धिविनायकस्तोत्र जयोस्तु ते गणपते देहि मे विपुलां मतिं स्तवनं ते सदा कर्तुं स्फूर्ति यच्छ ममानिशं प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकं त्वन्नाम्ना विक्लयं यान्ति दोषाः कलिमगलान्तका त्वदपदाब्जङ्कितश्चाहं नमामि चरणौ तव देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलः क्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वदपादयोरनन्यार्थी याचे सर्वार्थरक्षणं त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलं लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननोर्भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशुहस्तस्त्वं विघ्ननाशकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेषं त्वां जना जगुः नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपम्
नमामि एकदन्तं च दीनबन्धो नमाम्यहं नमनं शम्भुतनयं नमनं करुणालयं नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या बालचन्द्रगणेशयो नैवास्त्याशा च मच्चित्ते त्वद्भक्तेस्तवनस्य च भवेत्येव तु मच्चित्ते ह्याशा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं तेऽस्तु पादयोः शरण्यं मम नन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं च लभते धनम् पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडया पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकम् क्षणमासेः सिद्धिमाप्नोति न भवेदनृतं वचः गणेश चरणौ नत्वा ब्रूते भक्तो दिवाकरः हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं करतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये
नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्री एकदन्तगणेश स्तोत्र। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः। प्रणम्य तं प्रपूज्यादौ पुनस्तं मेनुमादरात् तुष्टुवुर्वर्ष संयुक्ता एकदन्तं गणेश्वर। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रोपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यम् हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपारचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्त आपुस्तमजं त्रिसंस्थास्तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद् वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विभुवं विभुव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः। सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः। एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूर्जवलमद्य संस्था यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्ष्यति वै समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणो विधिस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः। सर्वान्तरे संस्थितकमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः। यम योगिनो योगबलेन साध्यं कुर्वन्ति तमकः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनश्च वै तूष्णीं भावं प्रपद्येव नन्रतृहर्ष संयुताः सतानुवाच प्रीतात्मा ह्येकदन्तः स्तवेन वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः
एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरः शर्षिगणाश्किल मृणध्वं वरदोऽहमुवो दास्यामि मनसीप्सितम् भवत्कृतं नदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम् यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगं भल्लभे ध्रुवम् भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम् मारणोच्चाटनादीनि राज्यबन्धादिकं यचयत पठतां शृणत्वां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं च श्लोकाश्चैवेकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिम् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः कर्पुटः सर्वे भक्तियुक्ता गजानन श्रीसिद्धिविनायकस्तोत्र जयोस्तु ते गणपते देहि मे विपुलां मतिं स्तवनं ते सदा कर्तुं स्फूर्ति यच्छ ममानिशम् प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकम् त्वन्नाम्ना विक्लयं यान्ति दोषाः कलिमगलान्तका त्वदपदाब्जङ्कितश्चाहं नमामि चरणौ तव देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलः क्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वदपादयोरनन्यार्थी याचे सर्वार्थरक्षणं त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलं लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननोर्भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशुहस्तस्त्वं विघ्ननाशकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेषं त्वां जना जगुः नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपं नमामि एकदन्तं च दीनबन्धो नमाम्यहम् नमनं शम्भुतनयं नमनं करुणालयं नमस्तेस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या बालचन्द्रगणेशयो नैवास्त्याशा च मच्चित्ते त्वद्भक्तेस्तवनस्य च भवेत्येव तु मच्चित्ते ह्याशा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं तेस्तु पादयोः शरण्यं मम नन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं च लभते धनम् पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडयां पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकम् क्षणमासेः सिद्धिमाप्नोति न भवेदनृतं वचः गणेशचरणौ नत्वा ब्रूते भक्तो दिवाकरः हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं करतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं
ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तमलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्री एकदन्तगणेश स्तोत्र। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः प्रणम्य तं प्रपूज्यादौ पुनस्तं मेनुमादरात् तुष्टुवुर्स्वर्शसंयुक्ता एकदन्तं गणेश्वरं देवर्षय ऊचुः सदात्मरूपं सकलादिभूतममायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रोपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपारचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्त आपुस्तमजं त्रिसंस्थास्तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद् वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः।
तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विभुवं विभुव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जवलमद्य संस्था यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्ष्यति वै समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो विधिस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणोचलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितकमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तमकः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनश्च वै तूष्णीं भावं प्रपद्येव नन्रतृहर्ष संयुताः सतानुवाच प्रीतात्मा ह्येकदन्तः स्तवेन वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरः शर्षिगणाश्किल मृणद्धं वरदोऽहं वो दास्यामि मनसीप्सितम् भवत्कृतं नदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगं भल्लभे ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम् मारणोच्चाटनादीनि राज्यबन्धादिकं यचयत पठतां शृणत्वां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं च श्लोकाश्चैवेकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ओचुः कर्पुटः सर्वे भक्तियुक्ता गजानन श्रीसिद्धिविनायकस्तोत्र जयोस्तु ते गणपते देहि मे विपुलां मतिं स्तवनं ते सदा कर्तुं स्फूर्ति यच्छ ममानिशम् प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकं त्वन्नाम्ना विक्लयं यान्ति दोषाः कलिमगलान्तका त्वदपदाब्जङ्कितश्चाहं नमामि चरणौ तव
देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलाः क्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वदपादयोरनन्यार्थी याचे सर्वार्थरक्षणं त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलम् लंबोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननोर्भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशुहस्तस्त्वं विघ्ननाशकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेशं त्वां जना जगुः नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपं नमामि एकदन्तं च दीनबन्धो नमाम्यहं नमनं शम्भुतनयं नमनं करुणालयं नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या बालचन्द्रगणेशयो नैवास्त्याशा च मच्चित्ते त्वद्भक्तेस्तवनस्य च भवेत्येव तु मच्चित्ते ह्याशा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं तेस्तु पादयोः शरण्यं मम नन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं च लभते धनम् पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडया पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकं क्षणमासेः सिद्धिमाप्नोति न भवेदनृतं वचः गणेश चरणौ नत्वा ब्रूते भक्तो दिवाकरः।